सो भोजनात् पूर्वं अस्माभिः तन्त्रयुक्तीनां पृष्ठभूमिः कथं। सो तन्त्रयुक्ति वास् अ प्रोटोकाल् नाना भाषासु, संस्कृते इत्येव न, IKS इति वयम् एतद् वक्तुमिच्छामि। IKS इति वयं यदा वदामः IKS संस्कृते परिसीमितं नास्ति। अतः IKS इत्येतद् इंडियन नॉलेज सिस्टम्स इन्वॉल्व्स डिफरेंट languages of the past of Bharat, so including Tamil, Pali, Sanskritam, सर्वमपि अंतर्भाव्य। अतः IKS इत्येतत् संस्कृतस्य पर्यायपदम् इति कदाचित् यदि अस्माकं भावना स्यात् तत् किञ्चित् परिवर्तनीयम्। अन्यदपि फोक कल्चर अपि IKS एव। यत् जनजातीय कार्यकलापाः क्रियाकलापाः सन्ति तदपि IKS। IKS वेबसाइट पश्यन्तु भवन्तः, मिनिस्ट्री ऑफ एजुकेशन, तत्रापि एवमेव अस्ति। तस्य विस्तारः जनजातीयाः अभ्यासाः, गृहस्य ज्येष्ठाः यत् कुर्वन्ति तदपि IKS एव। नाम यदि कश्चन शिशुः समस्याम् अनुभवति, आरोग्यसमस्याम् अनुभवति, झटिति पितामही वा मातामही वा किञ्चित् गृह औषधं ददाति, अतः तदपि IKS एव। अतः ततः आरभ्य सर्वम् अपि IKS इति अस्माभिः अवगन्तव्यं। तस्य विस्तारः तावान्, अतः संस्कृते एव तत् IKS इति, संस्कृतम् IKS इत्यस्य पर्यायः न। अतः एव सो तन्त्रयुक्तिः परन्तु संस्कृतस्यापि महद्योगदानम् अस्ति तत्र IKS मध्ये, तदपि अवगन्तव्यम्। अन्यत् एतदपि वक्तुमिच्छामि। तन्त्रयुक्तीनाम् उदाहरणप्रदानात् पूर्वम् इदानीं वयं भगवद्गीता, मैनेजमेंट इन भगवद्गीता इति वयं शृणुमः कदाचित्। किं तत् मैनेजमेंट प्रिंसिपल्स वक्तुं भगवद्गीताम् उक्तवान् कृष्णः? न, तस्य उद्देश्यं भिन्नमासीत्। एकं शोकमोहमहोदधौ निमग्नाय अर्जुनाय उपदिदेश। अतः तस्मिन् नाम किञ्च शास्त्रीयदृष्ट्या पश्यामः चेत् मोक्षशास्त्रं तत् स्मृतिप्रस्थानम्। अतः उद्देश्यं तत्र मूलतः तत् मोक्षशास्त्रं, शोकमोहनिवारणार्थं यदस्ति तत्, किन्तु तत्र मैनेजमेंट प्रिंसिपल्स अपि अस्ति इति डेरिवेटिव वयं कुर्मः। ओ एवं एते अपि अंशाः ततः अर्थात् सिद्धाः भवन्ति। परन्तु तन्त्रयुक्तिः इत्यस्मिन् विषये तत् रिसर्च मेथडालजी इत्येतत् अर्थात् सिद्धं न, उद्दिष्टमेव तत्। इट वाज इंटेंडेड टू बी अ रिसर्च मेथडालजी। अतः तदपि अर्थात् सिद्धम् इति न भावनीयम्। अतः एव एकः श्लोकः तत्र चरकेण रचितः तन्त्रयुक्तीनां विषये, तदपि द्रष्टव्यम्। अधीयानोऽपि शास्त्राणि तन्त्रयुक्त्या विना भिषक् नाधिगच्छति शास्त्रार्थान् इति। अतः केवलम् आरम्भतः अन्तपर्यन्तं ग्रन्थस्य पठनेन, कवर् टु कवर् पठनमिति वदन्ति खलु, तेन किमपि न अवगम्यते। चरकसंहितायाः आरम्भतः अन्तपर्यन्तं पठितवान्, कौटिल्यस्य अर्थशास्त्रम् आरम्भतः अन्तपर्यन्तं पठितवान् इति चेत् तत्रत्य तन्त्रयुक्त्या विना, तत्रत्य मेथडालजी किं, तेन विना अध्ययनं करोति चेत् ततः यू मे कलेक्ट अ फ्यू फैक्ट्स बट यू विल नॉट नो हाउ टू अप्लाई। तो यदि तस्य एप्लिकेशन ओरिएंटेड नॉलेज आवश्यकं तर्हि वित् रिसर्च मेथडालजी इट हैज टू बी स्टडीड। तन्त्रयुक्तिम् आश्रित्यैव अध्ययनं करणीयम् इति। एकस्मिन्नपि तत्रैव वदति सः, एकस्मिन्नपि यस्येह शास्त्रे लब्धास्पदा मतिः स शास्त्रम् अन्यदप्याशु युक्तिज्ञत्वात् प्रबुध्यते इति। तन्नाम एकं शास्त्रं सयुक्तिकं यदि अधीते कश्चन, ओ अनेन विधानेन इदं शास्त्रं रचितम् इति विधानज्ञानपुरस्सरं, मेथडालजी ज्ञानपुरस्सरं यदि कश्चन किञ्चित् शास्त्रम् अधीते तर्हि सः अन्यशास्त्रमपि आशु प्रबुध्यते इति। स्वयं अन्यग्रन्थानां परिशीलनं कर्तुं प्रभवति। अहं कदाचित् ऐ थिङ्क् बहुभ्यः वर्षेभ्यः पूर्वं शलाकापरीक्षाविधानम् इति अस्ति अस्माकं शास्त्रपरम्परायां। शलाकापरीक्षाविधानम् इति किञ्चन परीक्षाविधानम् अस्ति।
शलाकां कुत्रचित् ग्रन्थे प्रवेशयन्ति, ग्रन्थः उद्घाट्यते, ततः वाक्यानि वक्तव्यानि, ततः विचाराः वक्तव्याः, वाक्यार्थः अपि करणीयः तत्र। एवं प्रतिशास्त्रं क्रियते स्म शलाकापरीक्षाविधानं। तद्विषये कश्चन लेखः मया लेखनीयः। तद्दृष्ट्या विदुषामपि दर्शनं कृतवान्, तैः सह संवादं कृतवान्। तदा अत्यन्तं ज्येष्ठाः आचार्याः उक्तवन्तः, मणिद्रविडशास्त्रिणः कदाचित् उक्तवन्तः, तैः सह सम्भाषणमासीत्। तदा काश्यां यदा तत्र एवं शलाकादिपरीक्षाविधानेन परीक्षा क्रियते स्म, परीक्षान्ते किमुच्यते इति चेत्, व्याकरणे परीक्षा चेत् तादृशपरीक्षां विधाय अनेन सम्यक् व्याकरणम् अधीतम्, इतराणि शास्त्राणि सः स्वयम् अध्येतुम् अथवा स्वयम् अवगन्तुं शक्नोति। सः शास्त्रे गतिमान् अस्ति, अस्मिन् शास्त्रे सः गतिमान्, इतरेषु शास्त्रेषु सः स्वयं तत्र तस्य मनः प्रवर्तयितुम् अवगन्तुं शक्नोति। तादृशम् अस्य सामर्थ्यम् अस्ति। अतः व्याकरणशास्त्रे परीक्षा चेदपि सर्टिफिकेट् इस् फार् आल् अदर् शास्त्रस्, तथा दीयते स्म। किमर्थमिति चेत् सः युक्तिज्ञः भवति। अनेन विधानेन इदं शास्त्रं रचितम्, इतरेषामपि शास्त्राणां का युक्तिः इति स्वयं तत्र युक्तिं ग्रहीतुं सः शक्नोति इति। अतः मेथडालजि इत्येतत् इत्यस्य विषये बहु महत्त्वं। प्राचीनग्रन्थे यथा उल्लेखः, यथा मया उक्तं, काश्यां परीक्षणविधानं सर्टिफिकेट् अथवा प्रमाणीक्रियते खलु। अयं विद्वान् इति प्रमाणीक्रियते, अस्मिन् शास्त्रे विद्वान्, इतराणि शास्त्राणि स्वयं सः अवगत्य तत्र व्याख्यां कर्तुमर्हति इति। किमर्थमिति चेत् सः युक्तिज्ञः इति। अतः इदानीं युक्तिविषये बहु उक्तम्। इदानीं युक्तिषु अस्माभिः प्रवेशः करणीयः। यथा मया उक्तं, कौटिल्य अर्थशास्त्रे नाम नानाग्रन्थेषु नानासङ्ख्यया विविधसङ्ख्यया युक्तीनां संख्या वर्तते। कौटिल्य अर्थशास्त्रे 32, चरकसंहितायां 36, सुश्रुतसंहितायां 32, अष्टाङ्गसङ्ग्रहे 36 इत्येवं नानासङ्ख्याः सन्ति तन्त्रयुक्तीनां संख्याः। आहत्य मया उक्तं 40 संख्या। सर्वमपि वयं यदा कम्पेर् कृत्वा स्वीकुर्मः 40 पर्यन्तं तन्त्रयुक्तयः सन्ति। परन्तु इदानीम् अहं यद् विवृणोमि तत् कौटिल्य अर्थशास्त्रस्य आधारेण याः 32 युक्तयः सन्ति, तदाधारेण वयं यदा पश्यामः, आरम्भे अपि मया उक्तं, तत्र 11 युक्तयः 32 तन्त्रयुक्तिषु ओरिजिनल कंटेंट क्रिएशन रिसर्च इति उच्यते खलु। अनुसन्धानं कृत्वा किं भवता नूतनं तत्र योगदानं कृतम् इति यदि प्रश्नः क्रियते, तो तद्दृष्ट्या 11 युक्तयः सः कुर्वन्ति। 12 युक्तयः पुनः तत्र ग्रन्थस्वरूपम् आपादयितुं, सुष्ठु एकं ग्रन्थं तत्र तादृशस्वरूपयुक्तम् आपादयितुं 12 युक्तयः। 9 युक्तयः भाषासम्बद्धाः इति। कासाञ्चन युक्तीनाम् अत्र विवरणं पश्यामः। तत्रापि 11 युक्तयः ओरिजिनल रिसर्च कंटेंट क्रिएशन निमित्तं भवन्ति इति मया उक्तं। कास्ताः 11 युक्तयः इति पश्यामः। एतासु युक्तिषु कानिचन उदाहरणानि वयं पश्यामः। अत्र आरम्भे संशयः इति अधुनापि उच्यते। अयं विमर्शः यः अस्ति, कंटेंट स्ट्रक्चर लैंग्वेज इति, तत् शास्त्रे न कथितं। कौटिल्येनापि भवद्भिः दृष्टं स्यात्। अधिकरणम् इत्यस्मात् इत्यस्याः युक्तेः आरम्भः कृतः। अधिकरणं, विधानं, योगः, हेत्वर्थः, पदार्थः इति तस्य पाठक्रमः भिन्नः। परन्तु किञ्चित् अर्थं पश्यामः चेत् अनेन क्रमेण पुनः युक्तीनाम् आयोजनम् अस्माभिः कर्तुं शक्यते। रीऑर्गनाइजिंग द युक्तिस्। तत्र आदौ संशयः इति युक्तिः भवितुमर्हति। संशयः खलु प्रवर्तयति अस्माकं चिन्तनं। तो संशययुक्तिः रिसर्च क्वेश्चन इत्यपि उच्यते। संशयपदस्य निर्वचनमपि अस्ति। तस्य सर्वमपि अत्रैव कृतमस्ति, कौटिल्येनापि कृतमस्ति। ततः विचारस्य आरम्भः भवति। इदम् एवं वा
अन्यथा वा इत्यादि तदा एव विचारः प्रवर्तते। अतः प्रथमा युक्तिः संशयः इति विचार ओरिजिनल कांट्रिब्यूशन निमित्तम्। इदानीं तद् फलं देवफलं यदा पतितं किमर्थम् इदं पतितं, किमर्थं न प्लवते इदम् इति तस्य मनसि कश्चन प्रश्नः संशयः उत्पन्नः। ततः सः चिन्तयितुम् आरब्धवान्। एवमेव कस्यापि किञ्चित् औत्सुक्यं, कुतूहलं, प्रश्नः, संशयः, ततः विचारस्य आरम्भः। परन्तु अद्यत्वे शोधकार्यरतानां नाम इट् इस् अनदर डिग्री टू बी अचीव्ड इति दृष्ट्या तत्र शोधकार्यप्रवृत्तिः इति कारणेन कस्यापि दोषः इति न, परन्तु द एजुकेशन सिस्टम that which we have inherited in our post colonial era तथा अभूत्। विद्यालयः प्रमाणपत्रार्थं, महाविद्यालयः प्रमाणपत्रार्थं, उच्चशिक्षणं तदनन्तरं PhD प्रमाणपत्रं, प्रमाणपत्रेण उद्योगः, एवं कृतमिति कारणेन genuine doubts, the genuine inquisitiveness, just to expand the frontiers of knowledge, genuine questions kadachit nagachati. Routine ekam machine iva abhut, एवं कुर्मः, एतत् समापयामः, पत्रं प्राप्नुमः, बहिर्गच्छामः इति अभूत्। परन्तु प्राचीनगुरुकुलेषु प्राचीनविधानेन अध्ययनवेलायां सर्वत्रापि तादृशप्रश्नः किमर्थम् इत्थम् इत्यादयः प्रश्नाः उत्पन्नाः आवश्यकाः च। तदा एव वस्तुतः नूतनज्ञानस्य आविष्कारः भवितुम् अर्हति। तो अतः संशयः, कश्चन संशयः यदि आगतः, ओ मम मनसि एव सः विनूतनः संशयः आगतः, तर्हि मम कपोले या कल्पना आगच्छति तदेव अहम् उत्तरत्वेन लिखित्वा समापयामि इति न करणीयम्। प्रश्नः, संशयः, विचिकित्सा भवति चेत् अग्रे अनुमतम् अपदेशः इति। एतद्विषये अन्येन केनापि चिन्तितमस्ति वा, अथवा समग्रे ब्रह्माण्डमण्डले ममैव कपोले सः प्रश्नः उत्पन्नः वा, अन्येनापि चिन्तितमस्ति वा इति विचारः करणीयः। सैन्स् मध्येपि तथा एव कुर्वन्ति। रिसर्च् प्राब्लम् अस्ति, has someone else discussed the same research problem? कदाचित् किं भवति, एकस्मिन् कोणे अहं PhD समापयामि, अपरस्मिन् कोणे अन्यः समाने विषये सः कार्यं कृतवान् स्यात्। किमर्थम् एवं रिडण्डेन्स्, रेपिटिशन् भवति? अवलोकनीयम्। तत्र सर्वत्र यः पठति लिखति परिपृच्छति पंडितान् उपाश्रयते इति सर्वत्र अटनीयं। चरकशब्दस्य स एव अर्थः, ट्रावेलिंग स्कॉलर्स इति उच्यते। नाम निरन्तरं प्रवासः करणीयः, कुत्र कुत्र किं किं प्रवर्तते इति चिन्तनं करणीयं, विचारः करणीयः, तदा ज्ञायते। अन्यथा इट विल बी रीइन्वेंटिंग व्हील, पुनः पुनः कृतस्यैव कार्यस्य चर्वितस्यैव चर्वणं भवति। तर्हि मनसि प्रश्नः उत्पन्नः, लेट इट बी ए जेन्युइन क्वेश्चन, तदा अन्ये कृतवन्तः वा न वा इति one should go around looking for the equal question, because भवितुम् अर्हति लॉजिकली कुत्रचित् विषयः अस्ति, संभावना अस्ति चेत् संशयस्य, अन्यस्यापि मनसि सा एव संभावना आगता स्यात्, एवं वा अन्यथा वा इति। तर्हि अन्येषां ग्रन्थानाम् अवलोकनं करणीयं। तदर्थं which is called as a literature review इति उच्यते। नाम अन्ये एतद्विषये लिखितवन्तः वा, लिखितवन्तश्चेत् कियत् लिखितवन्तः, कियत् पर्यन्तं तैः गतमस्ति अस्मिन् विषये इति विचारः करणीयः। तदर्थम् अनुमतम् अपदेशः इति युक्तिद्वयम्। तदा मम मनसि अयं प्रश्नः उत्पन्नः, इतरेषां समानविषये अहं चिन्तनं कृतवान्, मम समान विषये अन्ये ये एतद्विषये कृतवन्तः इति अवलोकनं कृतवान्, तत्र केचन कृतवन्तः सन्ति, परन्तु कियत् प्रमाणेन कृतं अत्र सर्वत्र न्यूनता वर्तते। देयर इज अ पॉसिबिलिटी। इदानीम् अहं मल्लिनाथस्य व्याख्यानविषये, कालिदासीय मल्लिनाथ रघुवंश व्याख्यानविषये कार्यं कर्तुम् इच्छामि। तर्हि अहम् अन्वेषणं करोमि कुत्र कुत्र किं प्रकाशितमिति। तर्हि अन्येन केनापि मल्लिनाथस्य व्याख्यानविषये कार्यं कृतमस्ति, तर्हि मया त्यक्तव्यं वा, तावदेव वा इति चेत् न। यः तत् कार्यं कृतवान्, यत् कार्यमस्ति तत् पूर्णतया अवलोकनीयम्।
यदा पूर्णतया अवलोकनं क्रियते तदा कुत्र गैप्स् अस्ति इति अवगन्तुं शक्यते। मम PhD थीसिस् उदाहरणमेव वदामि। तमिळ् भाषायां तन्त्रयुक्तयः सन्ति, संस्कृते अपि तन्त्रयुक्तयः सन्ति इत्युक्तम्। तर्हि has someone compared the tantra yuktis of Tamil tradition and some Sanskrita tradition इति यदा अन्वेषणं कुर्वन् आसम्, तस्मिन् विषये मया लेखितुं शक्यते मम थीसिस् विषये इति बहु तर्हि that will be a unique contribution that I will be making in my thesis इति महान् उत्साहः उत्पन्नः। परन्तु यदा अन्वेषणम् आरब्धवान् एकः न त्रयः कंपैरिजन् कृतवन्तः पूर्वमेव। तमिळ् तन्त्रयुक्तीनां, प्राचीन तमिळ् भाषायां तन्त्रयुक्तीनां, कौटिल्य अर्थशास्त्रस्य तन्त्रयुक्तीनां कंपैरिजन् जातम्। तर्हि मम अत्यन्तं तत्र निराशता उत्पन्ना। समाप्तं तत् कार्यं, तर्हि अहं किं लिखामि इति किमपि एकम् ऐ थाट् आफ् रैटिङ्ग् वन् होल् चाप्टर् आन् दट्। तर्हि अन्येन कृतं खलु, कार्यं समाप्तं खलु इति। तदा पुनः तेषाम् अवलोकनं कृतवान्। ये त्रयः पूर्वमेव कंपैर् कृतवन्तः तत्र देर् वेर् सो मेनी गैप्स्। कश्चन 20 युक्तीनामेव कंपैरिजन् कृतवान्, कश्चन 12 युक्तीनामेव कंपैरिजन् कृतवान्, अन्यः कश्चन 32 युक्तीनामपि कंपैरिजन् कृतवान्। परन्तु परस्परं तेषां कंपैरिजन् मध्ये साम्यं नासीत्, वैषम्यम् आसीत्। तमिळ् भाषायाम् इयं युक्तिः संस्कृत भाषायाः अस्याः युक्तेः समत्वं भजते इति एकः यदि वदति, अन्यः न एषा युक्तिः न अन्या युक्तिः इति, तर्हि ज्ञातं मया अत्र महती चर्चा अस्ति। तर्हि ये एतत् कंपैरिजन् कृतवन्तः तेषु एव किं नास्ति, ऐकमत्यं नास्ति। तर्हि प्रवेष्टुं तत्र अवसरः निश्चयेन अस्ति इति ते केन आधारेण कंपैरिजन् कृतवन्तः, वेर् दे वेरी सीरियस् अबौट् कंपैरिङ्ग् इट्, किमर्थं तेन अपरिपूर्णतया कार्यं कृतम् इत्यादि सर्वम् अवलोक्य मया आरम्भतः मया कंपैरिजन् कृत्वा मया विचारः लेखितुं शक्यः अभूत्। तस्मात् कारणात् लिटरेचर् रिव्यू मध्ये भवान् भवती वा मनसि यच्चिन्तयति तद् अन्येन कृतं चेत् सहजतया तथैव त्यक्तव्यः इति नास्ति। अन्येन कृतं चेत् युवर् ऐस् शुड् ग्लो। निश्चयेन सः कुत्रापि दोषं कृतवान् स्यात्, अत्र अवसरः अवश्यमेव भविष्यति। द्वौ त्रयः वा कृतवन्तश्चेत् इतोपि सौकर्यं। तेषां मते किं न भवति, ऐकमत्यं न भवति। इदानीं तन्त्रयुक्तीनामेव चरकसंहितायाः व्याख्यानत्रयमस्ति। एकैकः व्याख्याता समान चरकसंहिता तन्त्रयुक्तीनां विभिन्नरूपेण व्याख्यानं लिखति। एकः मम परिचितः वैद्यः, सः तदेव विषयं स्वीकृत्य व्याख्यातृषु तन्त्रयुक्त्युदाहरण निर्वचन विषये वैमत्यं विचार तत्र भेदः इति विषये थीसिस् कृत्वा प्राप्तवान्, शोध उपाधिं प्राप्तवान्। समीचीनकार्यं तत्। अतः वयं यदा अनुमतम् अपदेशः इति इतरेषां विचारं पश्यामः तर्हि आरम्भे किञ्चित् इण्डिकेशन् लभ्यते चेत् त्यक्तव्यं नास्ति, अधिकं प्रवेष्टव्यं तत्र। यु हैव् टु explore more, investigate more, whether they have done it completely or incompletely, or we can do more on that इति। यदा वयं तत्र गभीरतया चर्चां कुर्मः तदा हेत्वर्थः, हेतुः अर्थसाधकः हेत्वर्थः। व्हाट इज द कोर एरिया, व्हाट इज द कोर cause for this particular phenomenon। इदानीं यथा मया उक्तं तर्हि अत्र त्रयः तन्त्रयुक्तीनां विषये कंपैरिजन् कृतवन्तः। तर्हि किमर्थम् एतेषां विभिन्न चिन्तनम् इति, if that becomes your area of interest, कः हेतुः अत्र भेदे इति, if you explore that more you will get new insights। अनेन एतद्दृष्ट्या एवं विवरणं कृतम्, अस्य तु हेतुः भिन्नः। तर्हि एतस्य सर्वस्यापि सङ्ग्रहं कृत्वा एतेषां मति भेदस्य वैचित्र्यस्य च चिन्तनमेव मया कर्तव्यमस्ति इति तत्र क्रक्स् ऑफ द इश्यू यू कैन कैच होल्ड ऑफ। तद्गृहीतं चेत् शीघ्रं भवतः शोधकार्यम् अग्रे प्रवर्तते। अनन्तरं यदा तादृश शोधकार्ये प्रवृत्तिः भवति, देन्
you will come out with original contribution. Original research content. Research iti vadanti khalu. Anusandhanasya outcome कीदृशं भवेत्. What is Sanskrit kshetre Vishishya, what shall be the outcome? कालिदासस्य प्रकृति वैभव वर्णनम तेन किम अस्ति प्रकृतेः विषये अवश्यमेव ज्ञातव्यम् अस्ति परंतु संस्कृतज्ञैः what are all the types of original contribution research contributions that we can make इत्यस्य आवलिः अत्र अस्ति उपदेशः एकान्तः नियोगः अपवर्गः विकल्पः समुच्चयः अनेन रूपेण अस्माभिः ओरिजिनल कंट्रीब्यूशन कर्तुं शक्यते उपदेशः इति चेत् a suggestion एकान्तः इति चेत् a rule without exception नियोगः इति चेत् एकं कार्यम् अनेनैव विधानेन कर्तव्यम् अन्येन विधानेन न कर्तव्यम् इति विवरणं सा नियोगः एतत् सर्वम् ओरिजिनल कंट्रीब्यूशन अपवर्गः अपवर्गो नाम मोक्षः न अपवर्गो नाम एक्सेप्शन इति a rule with exception कदा rule with exception भवान् कर्तुं शक्नोति इति चेत् यदा if you have studied the field deeply तदा you would have observed the rule and you would have observed the occurrences of exceptions of the rule एतत् सर्वम् उदाहरणेन वदामि चेत् बहु स्पष्टं भविष्यति अनन्तरं विकल्पः so it can be either this way or that way इदानीं उदाहरणार्थं योगसूत्राणां व्यासभाष्यम् इत्यस्ति योगसूत्राणां व्यासभाष्यम् इति चेत् व्यासः एव लिलेख किं व्यासभाष्यं किन्तु पतञ्जलेः अनन्तरं व्यासः वा व्यासः तु प्राचीनः सः कथं तत्र पतञ्जलि सूत्राणाम् उपरि भाष्यं लेखितुं शक्तवान् इति चेत् स एकं मतं व्यासभाष्यम् इति नाम आगतमस्ति केचन विद्वांसः शोधकार्यं कृतवन्तः तत्र वेदव्यासः इति तत्र मातृकासु उल्लेखः अस्ति परन्तु विन्ध्यवासः इत्येतत् पदमेव यदा लेखनसमये गुरुः वदति इति विन्ध्यवासप्रणीतम् इदं भाष्यम् इति वदति तदा यः लेखकः अस्ति विन्ध्यवासः इत्येतत् तस्य कर्णे वेदव्यासः इत्यागतं तर्हि विन्ध्यवास वेद व्यास अल्पः एव भेदः अन्यः एवम् अत्र विकल्पस्य किमिति चेत् तर्हि व्यासभाष्यस्य लेखकः कः एकं मतं व्यासः इति अन्यद् मतं विन्ध्यवासः इति विकल्पः एवं शोधकार्येण अस्माभिः विकल्पाः अपि तत्र उत्तररूपेण विकल्पं वदति चेत् एकः निर्णयः भवता न उक्तः तर्हि भवता कांट्रिब्यूशन प्रयोजनं नास्ति दिस इज आल्सो ए कांट्रिब्यूशन यू हैव ब्रॉट इन अ वैलिड अल्टरनेटिव आंसर टू अ क्वेश्चन लेखकः कः व्यासः अपि विन्ध्यवासः अपि स्यात् इत्येवम् इफ यू ब्रिंग आउट दैट इज आल्सो युवर ओरिजिनल कांट्रिब्यूशन इत्येवं तत्र युक्तयः भवन्ति समुच्चयः अपि एकं कार्यं सिद्ध्येत् चेत् तत्र वाट् आर् आल् द कांट्रिब्यूशन समुच्चयो नाम तत्र योजनम् इत्यर्थः नाना विषयाणां योजनम् इत्यर्थः उदाहरणमस्ति अत्र तस्य युक्तेः कश्चन रोगी अस्ति चेत् वाट् आर् आल् द कांट्रिब्यूटिंग फैक्टर्स यः खलु वर्णश्च स्वरश्च इत्येवं कश्चन रोगी आगच्छति चेत् तस्य के अंशाः परिशीलनीयाः केषु दिनेषु किं मम ज्वरः अस्ति किञ्चित् कण्ठवेदना अस्ति एतद्वयं शृणोति चेत् स्वीकरोतु एतत् टैब्लेट् खादतु इति वदन्ति परन्तु पूर्वतनकाले वैद्यः यदा रोगिणं परीक्षते इह खलु वर्णश्च स्वरश्च सर्वम् उदाहरणमस्ति तस्य वर्णः कः अस्ति यः रोगी आगतः तस्य विवर्णता अस्ति वा हैज ही बिकम पेल वैवर्ण्यं जातं वा तस्य ध्वनिः कथमस्ति इत्येवं सर्वमपि परीक्षते अतः if all the factors are considered together then you can arrive at a original contribution iti bhavan nirnayam vadati chet tadapi there is that's also a original contribution so atah evam
उपदेश एकांत नियोग अपवर्ग विकल्प समुच्चय by doing experiments observations your original research outcome can be like this. अनन्तरं फाइनली ऊह्यम् इत्यस्ति. ऊह्यम् इति चेत् किम्? भवतः शोधकार्ये सर्वमपि भवान् वक्तुं न शक्नोति. दिङ्मात्रं प्रदर्श्यते इत्यपि अस्माकं शास्त्रे उच्यते. नाम अनया दिशा अन्यत् सर्वं गृहीतव्यम् इति. तदपि वक्तव्यम्. यदि सर्वाणि अपि उदाहरणानि भवान् सङ्गृह्णाति तत्र उदाहरण संग्रहे एव भवतः आयुः समाप्तं भवति. अनया दिशा all the homogeneous examples are to be नाम सजातीयानि उदाहरणानि स्वीकरणीयानि. अतः अथवा तत्तत् सन्दर्भानुगुण यथा सन्दर्भं निर्णेतव्यम् इत्यपि वक्तुं शक्यते. अतः तत् ऊह्यम् इति उच्यते. अतः all these go into creating original content. नाम संशयः अनुमतम् अपदेशः हेत्वर्थः is a preparation. तत्सर्वं यदि तादृशरूपेण सिद्धतां करोति चेत् your outcome will be उपदेशः अपदेशः एकान्तः इत्यादि. अनन्तरं सर्वमपि भवता output कर्तुं न शक्यते इति कारणेन what are the limits of your original contribution एतावत् वक्तुं शक्यते. इतः अग्रे स्वयं ऊहनीयम् इति उक्त्वा समापयितुं शक्यते. यतोहि ग्रन्थस्य समाप्तिः भवेत् खलु, तदर्थम् ऊह्यमिति. कानिचन उदाहरणानि पश्यामः. मया संशयस्यैव उदाहरणं पश्यामः. आदौ उभयतो हेतुमान् अर्थः संशयः इति कौटिल्यः वदति. उभयतः हेतुमान् अर्थः नाम उभयपक्षे अपि इश्यू वित् टू साइड्स वित् वैलिड कासेस्. एवमपि स्यात् एवमपि स्यात् इति यदा सन्दर्भः भवति सा संशयः. उदाहरणं किं? क्षीणलुब्ध प्रकृतिकम् अपचित प्रकृतिकं वा इति. पूर्वं मया उक्तम् अर्थशास्त्रस्य स्वरूपं किं? पृथिव्याः लाभः. नाम तस्य भूमिः विस्तारणीया. महाराजेन केनापि महाराजेन किं करणीयं? मम पूर्व पितर्जित भूमिः एतावदस्ति, तेन तुष्टः न वर्धनीयम्. one has to expand one's territories. तर्हि कस्य उपरि प्रथमम् आक्रमणं करणीयं? कस्य शत्रोः यदि भवान् न करोति सः करोति. तस्मात् कारणात् अवश्यमेव आक्रमणं करणीयं. परन्तु what is the ideal on which king you have to take your fight to इति चेत् क्षीणलुब्ध प्रकृतिकं वा अपचित प्रकृतिकं वा. one of virtuous character under worse troubles, another vicious character under less troubles and with disloyal subjects. एकः गुणसम्पन्नः शत्रुः अस्ति. परराजः एव, परराष्ट्रस्य राजा एव गुणी उत्तमः धर्मनिष्ठः अस्ति, परन्तु तस्य देशे दुर्भिक्षमस्ति. तत्र वृष्टिः नास्ति, धान्यसमृद्धिः नास्ति, परन्तु सः समीचीनः राजा. शत्रुः, परन्तु शत्रुः. तस्य उपरि आक्रमणं करणीयं वा? अन्यः अस्ति, सः अत्यन्तं धूर्तः असत् धर्मिष्ठः नास्ति, परन्तु तस्य राज्ये समृद्धिः अस्ति, किन्तु तस्य प्रजाः राज्ञः विषये आदरवन्तः न सन्ति. एतादृशः एकः शत्रुः अस्ति. दुर्बुद्धिः एकः, अन्यः धर्मिष्ठः एकः अस्ति. परन्तु उभयत्रापि उभयमपि बोथ आर इक्वली वैलिड. नाम धर्मिष्ठः चेदपि तस्य राज्ये किं नास्ति? समृद्धिः नास्ति. आक्रमणं करोति चेत् शीघ्रमेव ग्रहीतुं शक्नोति तद्राज्यम्. एतस्य आक्रमणं कुर्मः वा इति चेत् अत्रापि एतदस्ति. नाम अस्य प्रजाः राज्ञः आदरं न कुर्वन्ति. तर्हि अत्रापि प्रवेशः अस्ति. यतोहि शीघ्रं तस्य इदं कर्तुं शक्यते इति. तर्हि एवं संशयः. अस्य उत्तरं चिन्तयामः अनन्तरं. परन्तु ए क्वेश्चन विथ इक्वली वैलिड साइड्स. अयमपि अस्यापि एनमपि विरुद्ध्य युद्धं कर्तुं शक्नुमः, एनमपि विरुद्ध्य युद्धं कर्तुं
शक्नुमः इत्येवम् एकस्य संशयस्य उदाहरणं स्वयं कौटिल्यः वदति। एवम् अनेके संशयाः प्रकटिताः। अस्य उत्तरं किम्? स्वयं कौटिल्यः वदति अग्रे किमिति चेत् यः क्षीणलुब्धप्रकृतिकः नाम यस्य महाराजस्य प्रजाः लुब्धाः भवन्ति, किञ्चित् धनं ददाति चेत् किम् आगच्छति? स्वपक्षम् आगच्छन्ति। तादृश प्रजावान् राजा यः अस्ति तं विरुध्यैव युद्धं करणीयम् इति। यतोहि अयं धर्मिष्ठः राजा, तस्य धनधान्य समृद्धिः नास्ति चेदपि जनानां मानसं सः जितवान्। तस्मात् कारणात् अत्यन्तं कष्टम् अस्ति चेदपि सर्वे सम्भूय विरोधं कुर्वन्ति। अत्र तावत् किञ्चित् धनं यच्छामः चेत् किं भवति? सर्वे विघटिताः भवन्ति, शीघ्रं जयः साधयितुं शक्यते इत्येवं निर्णयः। अस्य निर्णयस्य अनुधावनं विचिन्त्य करणीयम्। तस्य आरम्भबिन्दुः कः? संशयः। तर्हि संशयः आवश्यकः वा न वा? अवश्यम् आवश्यकः। यदि अहं केवलं सिद्धान्तमेव वदामि, पूर्वपक्षं वा संशयं वा न चिन्तयामि चेत् तादृश शोधकार्ये सारः रसः अथवा गाम्भीर्यं न भवति। अतः अनेक संशयोच्छेदि परोक्षार्थस्य दर्शकं सर्वस्य लोचनं शास्त्रं यस्य नास्ति अंध एव सः इति एनं श्लोकं श्रुतवन्तः। शास्त्रं कीदृशं भवेत्? संशयोच्छेदि भवेत्। संशयोच्छेदि शास्त्रं भवेत् चेत् ततः पूर्वं किं भवेत्? संशयः भवेत्। अनेके यदि संशयाः न स्युः तर्हि शास्त्रं प्रवर्तनीयमेव नास्ति, शास्त्रस्य प्रसक्तिरेव नास्ति। तस्मात् शास्त्रस्य प्रवर्तनार्थं संशयाः अवश्यमेव उद्भावनीयाः। अतः आरम्भबिन्दुः, शोधकार्यस्य आरम्भबिन्दुः संशयः एव। अतः संशयः अत्यन्तं शस्तव्यः। किन्तु कृष्णः किं वदति गीतायां? संशयात्मा विनश्यति भोः। तर्हि कृष्णस्य अत्र सम्मतिः नास्ति वा? तस्य पदप्रयोगः द्रष्टव्यः। संशयात्मा, संशयात्मा इत्यस्य कः अर्थः? आत्मा इति शब्दस्य तत्र स्वरूपम् इत्यर्थः। यः संशयस्वरूपी एव सः विनश्यति, नाम सर्वथा संशयमेव करोति सः, उत्तरं कदापि न स्वीकरोति। संशयः आवश्यकः, संशयात्मत्वं न आवश्यकम्। श्रद्धावान् लभते ज्ञानं संशयात्मा विनश्यति इत्यत्र संशयः संशयात्मा अनयोः भेदः अवश्यं ज्ञातव्यः इति। अतः संशयः इति अन्यत्रापि एतदुदाहरणं तु मया अद्य प्रातः उक्तम्। अत्र एवम् असौ आह इत्यपदेशः। एवम् असौ आह बहु सरलं लक्षणं कृतमस्ति। अपदेश शब्दस्य कः अर्थः? एवम् अनेन रूपेण एषः वदति इति। मन्त्रिपरिषदि तत्र उदाहरणं पश्यन्तु। मन्त्रिपरिषदं द्वादशामात्यं कुर्वीत इति मानवाः, षोडश इति बारहस्पत्याः, 20 इत्यौशनसाः, यथा सामर्थ्यमिति कौटिल्यः इति मया प्रातः इदम् उदाहरणम् उक्तम्। इदानीं मन्त्रिपरिषदः संख्या निर्णेतव्या। तत्पूर्वं किं करणीयम्? अहमेव एकां संख्यां वदामि इति न वक्तव्यम्। अन्ये के के एतद्विषये चिन्तितवन्तः, किं किम् उक्तवन्तः इति अवलोकनीयम्। केवलं किं किम् उक्तवन्तः इति न अवलोकनीयम्, तेषां विचारस्य काचित् सरणिः कल्पनीया। कौटिल्यः कथं कृतवान् अस्ति पश्यन्तु। न्यूनसङ्ख्यातः अधिकसङ्ख्यां प्रति गतवान् अस्ति। 12 अमात्यम् इति मानवाः 12, षोडश इति बारहस्पत्याः 16, 20 इति औशनसाः 20। अतः लिटरेचर रिव्यू के एकस्मिन् विषये एतद्विषये उक्तवन्तः इति लिटरेचर रिव्यू एकं। लिटरेचर रिव्यू कृत्वा तत्र पूर्वोक्तविचाराणां ये यद्यद् उक्तवन्तः तस्य व्यवस्थापनमपि आवश्यकं। तदा एव यू विल गेट एन आइडिया एज टू हाउ टू रेस्पॉन्ड।
के किं किम् उक्तवन्तः तत्र संख्यानुगुणम् अत्र योजनं कृतमस्ति असेंडिंग ऑर्डर मध्ये। एतत्तु संख्यात्मक औट्पुट् अस्ति, परन्तु क्वालिटेटिव्लि अपि अस्माभिः चिन्तयितुं शक्यते के कथं नाम तत्र वयं शाङ्करभाष्यम् इदं पश्यामः। तत्र ब्रह्मसूत्रभाष्ये ब्रह्मसूत्रेषु वयं पश्यामः आदौ सूत्रेषु साङ्ख्यानां निराकरणं कृतमस्ति, अनन्तरम् इतरेषां क्रमशः तर्कपादः इत्यस्ति। ब्रह्मसूत्रे तर्कपादः इत्यस्ति, तस्मिन् पादे आरम्भे साङ्ख्यानां, तदनन्तरम् अन्येषां मतानां तत्र निराकरणं कृतमस्ति। तत्करणसमये आचार्य शङ्करः वदति प्रधानमल्लनिबर्हणन्यायेन इति। आदौ इदानीं 20 जनाः मया सह मल्लयुद्धं कर्तुम् आगताः। 20 जनैः सह मया युद्धं कर्तुम् एककालावच्छेदेन युगपद् युद्धं कर्तुं न शक्नोमि। तर्हि कथं कर्तुं शक्यते? हा, भवत्सु कः प्रधानः एकं निर्णीय प्रेषयन्तु इति। यदि प्रधानमल्लः अत्यन्तं बलिष्ठः भवत्सु नेता सः, तेन सह अहं प्रथमं युद्धं करोमि। तदा सः यदि पराजितः, भवतां खलु सः प्रतिनिधिः, यदि तस्य निबर्हणं जातं, तस्य पराजयः कृतः, इतरेषामपि पराजयः कृतः इत्येव अर्थः। परन्तु क्रमेण ततः दुर्बलानां सरलतया तत्र निराकरणं वा पराजयः वा सम्पादयितुं शक्यते। एवमेव वेदान्तमतस्य प्रधान तत्र पूर्वपक्षमतं किं? साङ्ख्यमतं। प्रथमं तस्य निबर्हणं, तदनन्तरम् इतरेषामपि क्रमेण दौर्बल्य अथवा सबल दुर्बलता व्यवस्थापनेन निराकरणं कृतमस्ति। अन्यदपि वयं भवन्तः द्रष्टुमर्हन्ति, तत्र सर्वदर्शनसङ्ग्रहग्रन्थे अपि तादृशव्यवस्था एव कृता अस्ति। चार्वाकदर्शनतः अद्वैतदर्शनपर्यन्तं गतमस्ति। व्यवस्था, कश्चन क्रमः आदृतः। देयर शुड बी अ लॉजिक इन सीक्वेंस। अत्र संख्यानुगुणम्, अत्र संख्या तत्र ऑर्गनाइजेशन ऑफ आइडियाज इति कृतमस्ति। एवं तत्र लिटरेचर रिव्यू कुर्मः, तस्य लॉजिकल ऑर्गनाइजेशन अरेंजमेंट करणीयम्। तदा स्फुरति अग्रे किं कर्तव्यम् इति। सा व्यवस्थाप्य स्वमतं वदति यथा सामर्थ्यमिति कौटिल्यः। एवं बहूनि उदाहरणानि, अनुमतमिति तन्त्रयुक्तिः, हेत्वर्थः इति तन्त्रयुक्तिः इत्यादि अस्ति। ओरिजिनल रिसर्च कांट्रिब्यूशन इति वदामः खलु। सो एकान्तः इत्यस्य उदाहरणं पश्यामः। सर्वत्र आयत्तम् एकान्तः अविकल्पेन यदवधारणेन उच्यते इति। तन्नाम that phenomena which is universally applicable without exception. So कौटिल्यस्य एव उदाहरणं पश्यामः। तस्मादुत्थानम् आत्मनः कुर्वीत राजानमुत्तिष्ठन्तम् उत्तिष्ठमानमनुत्तिष्ठन्ते भृत्याः प्रमाद्यन्तमनुप्रमाद्यन्ति कर्माणि चास्य भक्षयन्ति द्विषद्भिश्चातिसन्धीयते इति। तन्नाम राजा यः अस्ति सः सर्वदापि उत्थितः एव भवेत् इति। राजा सर्वदा सर्वथा जागृतः एव भवेत्। सः प्रमादं न कुर्यात्। he cannot slacken his vigilance. सर्वथा सः जागरूकः भवेत्। यदि राजानम् उत्तिष्ठमानम् अनुत्तिष्ठन्ते भृत्याः, यदि राजा जागरूकः, तदा तदा आगत्य एकैकस्य विभागस्य जनाः सम्यक् कार्यं कुर्वन्ति वा न वा इति यदि निरन्तरं पर्यवेक्षणपरः, तर्हि भृत्याः अपि किं कुर्वन्ति? निरन्तरं स्वकार्यं कुर्वन्ति। प्रमाद्यन्तम् अनुप्रमाद्यन्ति। अद्य मम जामिता, अहं गत्वा पर्यवेक्षणं सूपर्विजन् न करोमि इति चेत् अद्य राजा नागच्छति, अहं शयनं करोमि इति प्रमाद्यन्तम् अनुप्रमाद्यन्ति। कर्माणि चास्य भक्षयन्ति। एतेन यत् सत्कार्यं कृतमस्ति तदपि नाशयन्ति। तदपि ततोधिकं किं? द्विषद्भिश्च अतिसन्धीयन्ते।
ये वैरिणः सन्ति तैः साकमपि सन्धानं सन्धिं कुर्वन्ति इति। तस्मात् उत्थानम् आत्मनः कुर्वीत। तस्मात् कारणात् सर्वदा सर्वथा विना exception, without exception, a king should always be alert. Asya apavadaha, apavargaha, exception bhavitum arhati va? Bhavitum narhati. See, this is a original contribution of Kautilya. Etat original contribution. This is a original research contribution of Kautilya. How did he arrive at this? Sa bahuni udaharanani drishtavan. Bahavaha rajanah द्यूतकार्ये रताः युधिष्ठिरादयः द्यूतं कृतवन्तः स्वकर्तव्याच्युताः ये राजानः बहूनि उदाहरणानि अपि दत्तानि सन्ति कौटिल्यशास्त्रे बहवः स्वकर्तव्यपराः न अभवन् तेन कारणेन ते नष्टाः तस्मात् सः अवधारणेन कथयति सर्वदा सर्वथा राजा जागृत एव भवेत् so this is a crucial original contribution of Kautilya and तद आकाशात् न पतितं तद् ज्ञानं कथं प्राप्तं पूर्वं सः अपवर्गं कृतवान् सर्वत्र किं तत्र अपदेशं नाम एवमसौ आह इति नाना मतस्थ विचारान् सः दृष्टवान् अन्येषाम् अभिप्रायं श्रुतवान् तस्मात् एवं निर्णयं कर्तुं शक्तवन्तः एतत् केवलं पब्लिक् अड्मिनिस्ट्रेशन् अथवा राज्यशासनविषये एव न आयुर्वेदे अपि अस्ति पश्यतु त्रिवृत् विरेचयति मदन फलं वामयत्येव इति त्रिवृत् इति एकः पदार्थः अस्ति त्रिवृत् convolvulus terpethum a plant of valuable purgative properties ekam sasyam ekam herbal preparation made out of त्रिवृत् tat bhakshyate chet virechanam nama mala visarjanam tad nischayena bhavatyeva tad bhakshayati chet under no condition it will not work. It will work under all condition. If a herb has to be stated to work under all condition, saha experiment kritavan syat. Kashchana rogi asti tasmai dadmaha kim bhavati virechanam bhavati. Kashchana swasthaha asti tasmai dadmaha virechanam bhavati. Kashchana krishaha asti tasmai dadmaha विरेचनं भवति वा भवति कश्चन पुरुषः अस्ति काचित् महिला अस्ति कश्चित् बालः अस्ति कश्चित् वृद्धः अस्ति इत्येवं सर्वेभ्यः सर्व अवस्थास्थेभ्यः जनेभ्यः सः त्रिवृत् पदार्थं दत्तवान् विरेचनं जातमेव तस्मात् कारणात् त्रिवृत् विरेचयति एवमेव मदनफलम् इति किञ्चन फलं तद् भक्षयति चेत् वमनम भवत्येव अंडर ऑल कंडीशंस विदाउट एक्सेप्शंस एतत् सर्वं चरकः वा सुश्रुतः वा कथम् उक्तवन्तः पुनः आकाशात् तेषां ज्ञानं प्राप्तं वा न एक्सपेरिमेंट कृतवन्तः सी दीस् आर ऑल द आउटकम्स सी एकः नियमः अपवादं विना अस्ति इति कदा वक्तुं शक्यते भूयो दर्शनेन भूयः भूयः प्रयोगेन वयम् इदम् उदाहरणमपि वदामः खलु पर्वतो वह्निमान् धूमात् अनुमान प्रकरणे पठितवन्तः खलु तत्रापि अनुमानस्य हेतुः व्याप्तिग्रहणं व्याप्तिः नाम तत्र पक्षे हेतुसाध्ययोः साहचर्यस्य भूयो दर्शनं पुनः पुनः महानसे दृष्टवान् वने दृष्टवान् नाना संदर्भेषु हेतु साध्ययोः साहचर्य ग्रहणं not in one instance not in two instances in 100 instances if you see then you can say tvayoh sahacharyam asti iti bhuyo darshanam means experimenting observing again and again and again under various conditions tada atra evam nirnayam vaktum shaknoti idam phalam khadati chet vamanam bhavati त्रिवृतं भक्षयति चेत विरेचनं भवत्येव नो एक्सेप्शन एतत् सर्वं दीस् आर ऑल ओरिजिनल साइंटिफिक कॉन्ट्रिब्यूशंस बाय ऑब्जर्वेशंस एवं अन्यद् तस्यैव वेरिएशन अस्ति नियोगः इति पश्यतु अन्यदपि उदाहरणं सी
It is not that you have to make a groundbreaking discovery in your research. A gentle suggestion can also be, a suggestion can also be a research outcome. एतद् उदाहरणं पश्यन्तु, उपदेशः एवं वर्तितव्यम् इति उपदेशः इति। धर्माविरोधेन कामं सेवेत न निस्सुखः स्यात् इति कौटिल्यस्य उदाहरणम्। एवमपि जीवनं कर्तुं शक्नोति इति उपदेशः। एवमेव कर्तव्यम् इति नास्ति, एवमपि जीवने एनम् अंशमपि योजयितुं शक्नोति। इट्स् अ जेंटल सजेशन। किं कामः नाम इच्छा। इच्छा कश्चित् राजा राजऋषि वृत्तम् इत्यस्य अन्तः इदम् आगच्छति। कश्चन राजऋषिः यदि अस्ति तर्हि सः कथं जीवनं कुर्यात्? तस्य जीवने इच्छापूर्णमेव न भवेत् वा? सः काममेव न अनुभवेत् वा? पुरुषार्थेषु अन्यतमः खलु कामः। धर्म अर्थ कामः अस्ति खलु। तर्हि अत एव कौटिल्यः वदति धर्म अर्थ अविरोधेन कामस्य सेवनं करोतु। भवान् राजा निस्सुखः न स्यात्, सुखस्य त्यागं न करोतु। सुखस्य त्यागः न करणीयः, परन्तु धर्मस्य अर्थस्य विरोधेन विना। एतद् कृष्णः अपि तथैव वदति खलु, धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ, ये चैव सात्विका भावा राजसास्तामसाश्च ये इत्यादि। तस्मात् अत्र तर्हि कामः सेवनीयः एव वा? नास्ति। अहं ज्ञानी अस्मि चेत् कामसेवनेन विनापि अहं राजऋषिः भवितुं शक्नोमि, परन्तु कामः सर्वथा त्यक्तव्यः इत्यपि नास्ति इति। दिस् इस् अ जेंटल सजेशन। यथा पूर्वम् एकान्ते एवमेव कर्तव्यम् इत्युक्तम्, अत्र एवमेव कामस्य सेवनं करणीयमेव इति नास्ति। कामस्यापि सेवनं कर्तुं शक्नोति धर्मार्थ अविरोधेन। तद्विनापि भवान् राजा भवितुम् अर्हति इति। जेंटल एडवाइस, suggestion can also be your research contribution. It's not that a groundbreaking, just like a scientific eureka iti agatya नूतनं किंचित् प्रतिपादनीयम् इति नास्ति। विद्यमानस्यैव कश्चन some shade of meaning if you bring out, that is also a original valuable. See, अन्यथा किं भवति इति चेत्, if the suggestions are not brought out, ओ मया राजर्षिणा यदि भवितव्यं, मया सन्यासिना एव भवितव्यम् इति भावना आगच्छति। When you add this insight, किं भवति? This will balance a person. ओ सुखमपि सेवे तेन सह धर्मस्य अर्थस्यापि पालनमहं करोमि इति। केषाञ्चन तादृशवैराग्यभावः भवति, येषां तन्नास्ति, येषां सुखानुभवेन सह धर्ममार्गे वर्तनम् इत्यादि। See, these are all the ways in which you can originally contribute इति। इत्येवम् एतद् अपवर्गः इत्यपि अस्ति, एक्सेप्शन इति अस्ति खलु। नियमः, नियमस्य अपवादः। पाणिनिः उत्सर्ग अपवाद विचारान् कथयति खलु। सामान्य नियमः तस्य अपवादः इति। केवलं पाणिनीयशास्त्रे नास्ति, सर्वत्र सर्वशास्त्रेषु अपि अस्ति। अन्य उदाहरणं तदर्थमपि भूयो दर्शनम् आवश्यकं। पश्यतु, एकः नियमः एतेषु सन्दर्भेषु न अन्वेति इति वक्तव्यं चेत् कथं वक्तुं शक्यते? भूयो दर्शनं कृतं स्यात्। एतेषु सन्दर्भेषु अयं नियमः अन्वेति, इतरेषु सन्दर्भेषु नान्वेति इति चेत् येषु सन्दर्भेषु सः नियमः न अन्वितः तस्यापि अवलोकनं शोधकर्त्रा कृतं स्यात्। अतः भूयो दर्शनस्यैव फलम्, भूयो दर्शनस्यैव फलम् एकान्तः, भूयो दर्शनस्यैव फलम् अपवर्गः। उदाहरणं पश्यन्तु, नित्यम् आसन्नम् अरिबलं वासयेत् अन्यत्र अभ्यन्तरकोपशङ्कया इति। कश्चित् राजा तस्य सैन्यं कुत्र स्थापयेत् इति चेत् always army near enemy lines। नाम सामान्यतः सेना कुत्र भवेत्? सीमप्रदेशे भवेत्।
अरिबलं तत्र अरिबलस्य आसन्नभागे नाम नैकट्येन तत्र तेषां सैन्यं मम सैन्यं मुखामुखि यथा सियाचिन् मध्ये पाकिस्तान सैन्यमपि अस्ति अस्माकं सैन्यं तेषां साक्षात् पुरतः तिष्ठति एवं सामान्यतः अयम् उत्सर्गः परन्तु अन्यत्र अभ्यन्तरकोपशङ्कया यदि अन्तः एव देशस्य अन्तः एव काचित् समस्या अस्ति सर्वमपि बलं सीमप्रदेशे एव तिष्ठति चेत् अन्तः विद्यमान समस्यायाः कः निवारणं करोति अस्मात् तादृशसन्दर्भेषु सैन्यं अन्तः भवितुमर्हति अन्यथा सर्वथा कुत्र भवेत् सीमप्रदेशे एव भवेत् सो वन एक्सेप्शन अन्यद् एवमेव वैद्यकीये अपि उदाहरणमस्ति अस्वेद्याशोपसृष्टा अन्यत्र कीटविषात् इति यदि पॉइसनिंग भवति विषोपसृष्टिः भवति विषोपसर्जनं नाम विष संपर्कः भवति इफ समवन इज पॉइसन्ड का चिकित्सा कर्तुं शक्यते इति चेत् कदापि का चिकित्सा न करणीया इत्युक्तमस्ति अस्वेद्या विषोपसृष्टाः येषां विषाभिमर्शः अभूत् तेषां स्वेदन चिकित्सा कदापि न करणीया स्वेदनं नाम स्वेटिंग नाम तादृश चिकित्सा कदापि विषाक्तानां जनानां कृते न करणीयम् इति सामान्यो नियमः अन्यत्र कीटविषात् यदि कीटविषेण सह पीडितः अस्ति तदा स्वेदनं कर्तुं शक्यते कीटविषबाधा अस्ति चेत् स्वेदनं कर्तुं शक्यते अन्यथा अन्यस्मात् मूलात् यदि विष स्पर्शः जातः तर्हि तत्र स्वेदनं न करणीयम् अस्यापि भूयो दर्शनं कृतं स्यात् तदानीमेव निर्णयः कर्तुं शक्यः सो दीस् आर ऑल सम हिंट्स फॉर ओरिजिनल नॉलेज मया उक्तं खलु पश्यतु डायग्नोसिस मेथडोलॉजी अनेन च इति समुच्चयः सी वैद्यः रोगिणं परीक्षेत कथं रोगिणं परीक्षेत के अंशाः रोगिणी द्रष्टव्याः इह खलु वर्णश्च स्वरश्च गन्धश्च रसश्च स्पर्शश्च चक्षुश्च श्रोत्रञ्च घ्राणञ्च रसनञ्च स्पर्शनञ्च सत्त्वञ्च भक्तिश्च शौचञ्च शीलञ्च आचारश्च स्मृतिश्च आकृतिश्च इतोपि महती आवलिः अस्ति परीक्षाणि प्रत्यक्ष अनुमान उपदेशैः आयुषः प्रमाणावशेषं जिज्ञासमानेन भिषजा यदि कश्चित् भिषके आगतः रोगी कियत्कालं जीवेत् इति ज्ञातुमिच्छति तर्हि वर्णः स्वरः गन्धः रसः स्पर्शः चक्षुः श्रोत्रं सर्वं कथमस्ति सामर्थ्येन इदानीन्तनकाले किं वदन्ति मास्टर् हेल्त् चेकअप करोति चेत् सर्वान् अंशान् समेत्य समुच्चित्य परीक्षते चेदेव अयं कियत्कालं जीवति इति वक्तुं शक्नोति तर्हि समुच्चययुक्तिः अत्र अस्ति तन्नाम यावद्भिः उपायैः सः रोगी परीक्षते चेत् परिपूर्ण परीक्षणं भवति ते सर्वेपि उपायाः योजनीयाः what are all the available ways in which you can examine a thing sarvamapi yojaniyam iti tada your diagnosis will be comprehensive ityapi research outcome bhavitum arhati ityevam original content निर्मातुं तत्र भवद्भिः एताः युक्तयः उपयोक्तुं शक्याः इदं to which extent you can make original contribution idam atra ऊह्यम् इति कदा वक्तुं शक्नोति इति चेत् तस्यापि अनुक्तकरणम् ऊह्यम् तत्रापि the doing of that which not been expressly stated नाम अनया दिशा अस्य समाधानम् अन्विष्यन्तु इति दिङ्मात्र दर्शनं क्रियते इति उच्यते खलु तद् ऊह्यमिति उदाहरणं पश्यन्तु यावद्दाता प्रतिगृहीता च नोपहतौ स्यातां तथानुशयं कुशलाः कल्पयेयुः इति उदाहरणं कश्चन उक्तवान् अहं भवते भूदानं करिष्यामि गिफ्ट अहं भवते एतावत् एकर् परिमित भूमिं दानरूपेण दास्यामि अथवा तत्र उपाहार रूपेण गिफ्ट रूपेण अहं दास्यामि
इति उक्तवान्। अनन्तरं यदा तं गत्वा मया अहं पृष्टवान् तदा न ददामि इति वदति। तदानीं सर्वेषां पुरतः मया घोषणा कृता सभायां मैक् पुरतः। तदा तस्य गृहं गत्वा यदा पृष्टवान् तदा सः न ददामि, तथा किमपि मया न उक्तम् इति चेत् एषः यः यस्मै आश्वस्तं सः कोर्ट् गन्तुं शक्नोति। कोर्ट् गत्वा तस्य समाधानं कथं करणीयं, केन प्रमाणेन करणीयम् इति चेत् यावत् दाता प्रतिगृहीता च नोपहतौ स्याताम् इति। एतत् ऋणं नास्ति, लोन् नास्ति। एषः केवलं किम् उक्तवान्, आश्वासनम् उक्तवान्, तावदेव। इट् इस् नाट् बैण्डिङ्ग् अपान् हिम्। अतः दातुः अपि कष्टं न भवेत्, परन्तु सर्वेषां पुरतः आश्वस्तं तस्य वचनस्य किञ्चित् मूल्यं नास्ति वा, तस्यापि क्लेशः न भवेत्। तथा सेटल्मेण्ट् कारणीयम्। नाम सः 10 एकर् ददामि इति उक्तवान् चेत् अट्लीस्ट् एकर् त्रयं प्रापणीयं। तथा तत्र क्वाण्टिटी न उक्तमस्ति, कियत् इति न उक्तमस्ति, कथम् इत्युक्तम्। उभयोः अपि यथा हानिः न भवेत्, दाता च प्रतिगृहीता च उपहतौ न स्याताम्, तथा अनुशयं कुशलाः कल्पयेयुः। ये तत्र अहं निर्णयं न वदामि, कौटिल्यः वदति गिफ्ट् ददामि इत्युक्त्वा यदि कश्चन न ददाति तर्हि कथं तस्य दण्डः इति अहं न वदामि। भवन्तः तत्तत् सन्दर्भे उपविश्य चिन्तयन्तु, दातुः प्रतिगृहीतुश्च क्लेशः यथा न स्यात्, हानिः न स्यात्, तथा सेटल्मेण्ट् कारयतु इति तत्सन्दर्भे ऊहनीयम्। तस्य दिङ्मात्रं दर्शितम्। एवमपि भवन्तः ओरिजिनल् कान्ट्रिब्यूशन् कर्तुम् अर्हन्ति। सर्वं विचिन्त्य एतादृश लेखनं भवन्तः, दीस् आर् आल् सो डौट्, लुकिंग अप previous references, finding out root cause, stating rules, refining rules, bringing forth situations in which similar rules has to be adopted. एतत् सर्वं कुर्वन्ति चेत् भवतां योगदानम्, ओरिजिनल कांट्रिब्यूशन इत्येतत् अत्यन्तमेव समीचीनं तत् भवितुमर्हति। किं कर्तुं शक्यते इति चेत् भवन्तः एकम् एक्सर्सैस् कर्तुमर्हन्ति। लेखनानि स्वीकृत्य इदानीं लेखनं पठन्ति, न्यूस् पेपर् मध्ये आर्टिकल् पठनस्य अभ्यासः अस्ति वा? लेखनानि पठनीयानि, कालम्, ओपिनियन् कालम् सर्वं भवति, तद्वयं पठामः चेत् का युक्तिः अस्ति ओपिनियन् कालम्स् मध्ये पठितुं शक्यते। सैन्टिफिक् रिसर्च् पेपर्स् अथवा भवत् क्षेत्रीय शोधपत्राणि तत्र पठितुं शक्यते। तत्र एषः किं वदति, सः उपदेशं करोति वा, अपदेशं करोति वा, एकान्तं वदति वा, विकल्पं करोति वा, संशयः अत्र अस्ति वा इत्येवं नाना तन्त्रयुक्तीनां परीक्षणं भवन्तः कर्तुमर्हन्ति। सामान्यलेखनान्यपि भवन्तः अवलोकयन्ति चेत् काः युक्तयः अत्र प्रयुक्ताः इति युक्तिरूप उपनयनं धृत्वा यदि भवन्तः एकैकमपि लेखं पठन्ति तर्हि स्वयमेव भवतां लेखनसमये ताः युक्तयः तत्र प्रविशन्ति। अन्यथा किं भवति इति चेत् तत्र एकं सुरूपं न भवति। तस्मात् युक्तिप्रेरिताः सन्तः शोधग्रन्थान् पठन्तु इति। एवमेव तत्र भाषादृष्ट्यापि स्ट्रक्चर्, केवलं निमेषत्रये अहं समापयामि। कंटेंट विषये मया उक्तम्, समीचीन पायसं कृतमस्ति। उपदेशः, अपदेशः, एकान्तः, नियोगः, अपवर्गः, ऊह्यं, सम्यक् पायसं निर्मितं, मिष्टान्नं निर्मितं। मिष्टान्नं कथं परिवेशनीयं, मिष्टान्नस्य परिवेशनं कथं करणीयम्? एकं पिण्डं कृत्वा खादतु इति क्षेप्तव्यं वा? कथं परिवेशयामः? समीचीन पात्रे परिवेशयामः खलु। तद् पात्रमपि शुद्धं, तत्र पुष्पादि नाम एकं पोर्सिलैन् इति वदामः, चैना इति वदामः, तादृश सुन्दर पात्रे तत्र सुन्दरं तद् भोजनं सम्यक् निर्मितं, प्रयासेन निर्मितं पात्रमपि कथं भवेत्? समीचीनं भवेत्। तदा एव
तस्य आस्वादनं सम्यक् कर्तुं शक्नुमः। पात्रमेव शुद्धं नास्ति परन्तु वस्तु समीचीनमस्ति, भोक्तुं शक्नुमः वा? आस्वादयितुं मनः एव न भवति। सम्यक् कृतं परन्तु अशुद्धे पात्रे स्थापितवन्तः, कथं वा भोक्तुं शक्यते? तस्मात् अथवा पात्रं शुद्धं परन्तु ततः स्रवति, ग्याप्स् अस्ति, रन्ध्रम् अस्ति, खादितुं शक्नोति वा स्वस्थतया? न, शरीरस्य उपरि सर्वत्र पतति तत्। गुलाब् जामुन् अद्य खादितवन्तः, तस्य रसः अस्ति, समीचीनमस्ति, परन्तु तत् रसः शरीरे सर्वत्र स्रवति चेत् सर्वत्र रन्ध्रमयम् अथवा अशुद्धं पात्रं शक्यते। पात्रमपि कथं सज्जीकरणीयम्, अत्र पात्रस्य विषये नास्ति, स्ट्रक्चरिङ्ग्, हौ टु स्ट्रक्चर् युवर् कण्टेण्ट् तद्विषये अस्ति। अधिकरणं विधानं, केवलं नामोल्लेखपुरस्सरं गच्छामि, भवन्तः तु शोधकर्तारः अवगच्छन्ति एव। अधिकरणं विधानम्, अधिकरणस्य विवरणं मया पूर्वमेव कृतं। नामकरणं, शोधग्रन्थस्य नामकरणं। विधानं नाम किं? टेबल् आफ् कण्टेण्ट्स् इति। टेबल् आफ् कण्टेण्ट्स् इत्येतत् अधुनातनं नास्ति, प्राचीनकाले एव शास्त्रस्य प्रकरणानुपूर्वी विधानं, कस्य प्रकरणानन्तरं किं प्रकरणम् आगच्छति इति व्यवस्थापनमस्ति खलु। सो स्ट्रक्चर् तन्मध्ये आगच्छति। उद्देशः, निर्देशः, संक्षेपेण कथनं, तस्यैव विस्तारः। पृथिव्यप्तेजो वायुवाकाश कालदिगात्ममनांसि नवैव इति नवद्रव्याणि उक्त्वा सः उद्देशः। तत्र गन्धवती पृथिवी इति पृथिव्याः लक्षणस्य विस्तारः क्रियते। अनन्तरम् अपाम्, अनन्तरं वायोः, अनन्तरं तेजसः, अनन्तरम् आकाशस्य क्रमपरिवर्तनम्। एवं तस्य एक उद्देशः, आवलिः वक्तव्या, आवलिक्रमम् अनुल्लङ्घ्य तस्य विवरणमपि कर्तव्यम्। प्रमाणविपर्यय विकल्पनिद्रा स्मृतयः इति योगसूत्रम्। प्रत्यक्षानुमानागमाः प्रमाणानि, प्रथमं प्रमाणमुक्तम्। विपर्ययः, विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम्। प्रमाणविपर्यय विकल्प, शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। आवलिं कृत्वा यथासङ्ख्यं तस्य विवरणम्, उद्देशः, निर्देशः। अन्यां काञ्चित् आवलिं कृत्वा अन्येन क्रमेण प्रतिपादयामि चेत् भग्नं पात्रम् इत्यर्थः। तथा तेन एवमेव पूर्वपक्षः, उत्तरपक्षः, समर्थनं, तस्य खण्डनं। तत्रापि पूर्वं मया यथा उक्तं पारदौर्बल्यं, किम् अत्यन्तं सबलं, ततः न्यूनबलयुक्तं, न्यूनबलयुक्तं, न्यूनबलयुक्तम् इति पूर्वपक्षाणाम् आयोजनं, प्रतिपूर्वपक्षं सम्यक् तस्य उत्तरप्रतिपादनं, स्ट्रक्चरिङ्ग्। एवमेव अतिक्रान्तावेक्षणम्, अनागतावेक्षणम्। अतिक्रान्तावेक्षणम् इदानीं पश्यन्तु, पञ्चमाध्याये अस्ति, भवतः लेखनस्य पञ्चमाध्याये अस्ति। पूर्वतन तृतीयाध्याये कश्चन विषयः उक्तः, पञ्चमाध्याये अपि तस्य विचारः आगच्छति चेत् किं करोति? पुनः पञ्चमाध्याये समग्रं विचारं विवृणोति वा? नास्ति। अस्य विषयविस्तारः पूर्वत्र दृश्यताम् इति। अथवा अग्रिम नवमाध्याये कश्चन विषयः सम्यक् तत्र प्रतिपादयितुं शक्यते, तर्हि अत्र विवरणं न करोति। किं वदति? नवमाध्याये पश्यन्तु इति वदामः। अतः कस्मिन् सन्दर्भे कस्य विस्तारः, अन्यथा पूर्वत्र अवलोकयन्तु अथवा अग्रे एतेन किं भवति इति चेत् आवृत्तिः, जामिता निवारयितुं शक्यते। अनन्तरं ग्रन्थस्य विस्तारः अपि न्यूनीकर्तुं शक्यते। अनेन भवतः एव शोधग्रन्थे कुत्र किं लिखितवान् अस्ति भवान् इति भवान् सम्यक् जानाति। तृतीयाध्याये एतत् लिखितवान्, पञ्चमाध्याये तदस्ति, नवमाध्याये तदस्ति इति स्वविषयस्य स्वाम्यमपि भवति। ओ एषः यदा सः पठति कश्चन अतिक्रान्तावेक्षणम्, अनागतावेक्षणम् इति युक्तिः अत्र प्रयुक्ता इति चेत् अयं ग्रन्थकृत् स्वस्य ग्रन्थमेव सम्यक् जानाति। अन्यथा बहुधा वयमेव लिखामः, वयमेव विस्मरामः। तर्हि अतिक्रान्त परीक्षकाणामपि थीसिस् इवाल्युवेशन् ये कुर्वन्ति तेपि तत्र आश्वस्ताः भवन्ति। ओ एषः जानाति कुत्र विस्तारः करणीयः, कुत्र तस्य केवलम् उल्लेखः करणीयः। एवमेव यथा ग्रन्थविस्तारः एवं नियमविस्तारः अपि। एकस्य कृते नियमं कृतवान्, अन्य संवादि सन्दर्भे तस्यैव नियमस्य उपयोगं यदि वयं कुर्मः, अतिदेशः, प्रदेशः, प्रसङ्गः इत्यादि सर्वं तत्सन्दर्भे भवति। क्रमेण एतस्य विस्तार सोदाहरणं प्रतिपादनीयं। यथा
अन्ययुक्तीनाम् उदाहरणानि सन्ति. So recycling rules created, not creating more and more rules, using similar rules for different contexts. एवमेव विपर्ययः इति. अनेन क्रमेण उक्त्वा एतस्य ऑपोजिट विपर्ययः इति वक्तुं शक्यते. परस्य वाचि वक्त्रे प्रसन्नतायां दृष्टायाम्. इदानीं कश्चन दूतः अन्य महाराजं द्रष्टुं गच्छति. तदा आगच्छतु, उपविशतु, एतत् फलानि स्वीकरोतु, पुष्पाणि स्वीकरोतु. परस्य वाचि वक्त्रे अन्यः महाराजः मां सम्यक् स्वागतीकृतवान्, तस्य वचनान्यपि मृदूनि इति चेत् मम कार्यं सिद्ध्यति इत्यर्थः. विपरीतमतुष्टस्य एकेन वाक्येन. परस्य वाचि वक्त्रे यदि असन्तोषः तर्हि कार्यं नष्टम् इति न वक्तव्यम्. परस्य वाचि वक्त्रे प्रसन्नतायां लब्धायां कार्यं सफलं. विपरीतम् अतुष्टस्य तर्हि विपरीतं नाम तस्य वाक् समीचीना नास्ति, ओ आगतवान् वा उपविशतु इति. तथा तत्सर्वं विपरीतम् इति एकेन पदेन गृहीतुं शक्यते. तस्य नेगेशन् एकेन पदेन गृहीतुं. सी पश्यतु, मेनी सेंटेन्सेस् आर् अवॉइडेड इति विपरीतम् इति एकस्य पदस्य प्रयोगेन. सो एतत् सर्वं स्ट्रक्चरिंग दृष्ट्या साहाय्यं करोति. प्रत्येकस्य उदाहरणं, विवरणं, प्रयोजनं सर्वमस्ति. सर्वमपि अभ्यस्तव्यम्. अन्तिमभागः अस्ति भाषा इति. भाषा अपि कथं भवेत्? शोधस्य भाषा भवेत्. संभाषणस्य भाषा न भवेत्. तत्रापि शोधस्य भाषा कीदृशी? तत्र नवयुक्तयः भवन्ति. शोधस्य भाषा शुड क्लारिफाई एंड एक्सप्लेन. जनाः किमर्थं रिसर्च पेपर पठन्ति? कुत्रचित् स्पष्टतां प्राप्तुम् इच्छन्ति. एतद् एवं वा एवं वा इति. अयं शोधं कृतवान्, तस्मात् विचारविस्तारः आवश्यकः. अतः व्याख्यानं, पदार्थः, योगः, उपमानं, निदर्शनम्, उदाहरणानि भवेयुः. तदा एव अवगन्तुं शक्यते. केवलं द्वित्रवचनान्येव वदामि. तस्मात् शोधस्य भाषा तादृशी भवेत् येन पठितॄणां बोधः जायेत. परन्तु केवलम् एक्सप्लेनेशन एव न भवेत्, इम्प्लाई अपि भवेत्. तन्नाम एकं पठति चेत् मनसि अन्यत् स्फुरेत्. ध्वनिः अपि भवेत् भाषायां. नक्तं दधि भुञ्जीत इति चेत् न नक्तं दधि भुञ्जीत न चाप्यघृतशर्करम् इति यदि उच्यते, रात्रौ दधि भोजनं न कर्तव्यम् इति चेत् कः अर्थः? दिवा कर्तुं शक्यते इत्यर्थः. अतः तादृश नाम बुद्धौ तर्हि दधिरूप पदार्थः न खादनीयः एव वा? रात्रौ न खादनीयः. कदा खादितुं शक्यते? दिवा खादनीयम् इति वक्तुं नापेक्षितम्. जनानां रात्रौ न भुञ्जीत इति अस्तु अहं दिवा भुञ्जे इति यथा बुद्धौ आगच्छति तथा भाषा भवेत्. भाषायां तादृशाः अंशाः स्युः. उक्तं किञ्चित् तेन स्फुरितम् अग्रिम अन्यदपि किञ्चित् मनसि स्फुरेत्. ध्वनियुक्ता भाषा भवेत्. सा शास्त्रीया भाषा. सर्वमपि हे रात्रौ भोजनं न करोतु, दिवा समये भोजनं, एतत् सर्वं परस्पर मित्राणां मध्ये सम्भाषणे भवितुमर्हति, न तु शास्त्रग्रन्थे. शास्त्रग्रन्थे वाक्यशेषः, अर्थापत्तिः, एतत् सर्वम् उपयोक्तव्यं. तदा तदा कश्चन अध्येता समीचीनं. यं ग्रन्थं गृहीत्वा चिन्तनं करोति तं ग्रन्थं जनाः परिरक्षन्ति. अत्र चिन्तयितुं किमपि नास्ति, सर्वं लिखितमस्ति. नावल् अस्ति, आरम्भतः अन्तपर्यन्तं सर्वम् अस्ति व्यक्तम्. अन्यत् न्यूस् पेपर् मध्ये सर्वं व्यक्तं. पुनः तस्य उपयोगं कुर्मः वा? न कुर्मः. एकवारं पठितं चेत् तत् वेस्ट् पेपर् एव. परन्तु शास्त्रग्रन्थाः तथा न. नाना विषयाः मनसि स्फुरेयुः, चिन्तनं प्रेरयेयुः. तथा भाषा भवेत्. अनन्तरं यदि भवता आविष्कृतस्य विषयस्य सूचनार्थं पदानि न सन्ति तर्हि किं कर्तव्यम्? पदानि आविष्कर्तव्यानि. स्वसंज्ञा इति. नाम यू हैव पुश्ड द नॉलेज टू अ ग्रेटर एक्सटेंट
तर्हि तस्य शब्दः नास्ति, तर्हि शब्दमपि सृजतु। तो क्लारिफै, एक्सप्लेन, इम्प्लाई, रिफाइन and invent. See, यथा भौतिक प्रपंचे इन्वेंशन भवति, you can match that invention outside by invention in your language. अतः नूतन पदानामपि सृष्टिं करोतु। भवदीय वैज्ञानिक गवेषणस्य फलं यदस्ति तत् सूचयितुं तस्यापि उदाहरणानि सन्ति, परन्तु विस्तरभिया अत्र मया भवतामपि जामिता भवेत्, परन्तु ऊह्यम्, अहम् ऊह्यरूपतन्त्रयुक्तिम् उपयुज्य अत्र स्थगयामि। तर्हि भवन्तः ऊहितुं शक्नुवन्ति कंटेंट, स्ट्रक्चर, लैंग्वेज अनया दृष्ट्या वयं यदि व्यवस्थितं चिन्तनं कुर्मः, there will certainly be a qualitative improvement in each of your research thesis that you are going to do. There is no doubt about it. Atah take Tantrayuktis seriously and then look at all these examples. Mama shodha karye asya katham upayogah bhavitumarhati iti chintayanti chet भवतामपि शोधकार्यम् अनितर साधारणं भवति। IKS इति वयं यद् वदामः इंडियन नॉलेज सिस्टम, तत्रापि भवता विशिष्टं योगदानं कृतं स्यात् इत्येतावदुक्त्वा विरमामि। धन्यवादः।